प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं ब्रह्म चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति च अष्टमम् नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना पत्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषाञ्जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यैस्तु भक्त्या स्मृता तेषां सिद्धिः प्रजायते प्रेत चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढाः देव्यः क्रोधसमाकुलाः शङ्खम् चक्रङ्गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थम् देवानाञ्च हिताय वै महाबले महोत्साहे महाभय विनाशिनी राहिमान् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनी राश्याम् रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता दक्षिणेवी वारुणी रक्षेत् वायव्यां मृगवाहिनी वायव्या रक्षकौबेरी ईशान्या शूलधारिणी ऊर्ध्वं ब्रह्माणी मे रक्षेत् अर्धस्ता दैष्णवी तथा दश दिशो रक्षेत् चामुण्डा शववाहना जयामे चाकृतस्थातु विजया स्थातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखां मे द्योतिनी रक्षे उमामूर्ध्नि व्यवस्थिता माला ललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अर्हरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकाञ्चित्र घण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षे, वाचम् मे सर्वमङ्गला ग्रीवायां भद्रकाली ग्र पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकान्नलकूबरी खड्गधारिण्युभौ स्कन्धौ बाहूमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीस्तथा नखा छूलेश्वरी रक्षेत् कक्षौ रक्षेन नलेश्वरी स्तनौ रक्षेन महालक्ष्मीः मनश्शोकविनाशिनी हृदयन् ललिता देवी उदरं शूलधारिणी नाभौ कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा कट्याम् भगवती रक्षेत् जनुरी विन्ध्यवासिनी भूतराधा च मे ऊरू महिष जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी भयोर्नारसिंही च पादौ चामित तेजसी पादाम्बुली रक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केषांश्चैवोध्वेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती अन्त्राणि मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वाला न खज्ज्वाला अभेद्या सर्वसन्धिषु शुक्रम् ब्रह्माणि मे छत्रेश्वरी तथा अहंकारं मनो बुद्धिम् रक्ष मे धर्मचारिणी प्राणापानौ तथा समानो समारोदानमेव च यशः कीर्तिं च च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणी मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्ष्येन्महालक्ष्मीः भार्याम् रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् विजया सर्वतस्थिता स्थिता रक्षा रक्षाहीनम् तु यत् स्थानम् कवचेन तु तत् रक्ष मे देवि जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यम् यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः कामयते कामम् तन्तम् प्राप्नोति निश्चितम् परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्व त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदन्तु देव्याः कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवीकला भवेत्तस्य त्रैलोक्येऽप्यपराजितः जीवेद् साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम् जङ्गमम् वापि कृत्रिमम् चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेशराश्चैव जलजाश्चोपदेशिकाः पुलजा पुरजामालाः शाकिनी डाकिनी तथा अन्तरिक्षचराघोराः डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्व राक्षसाः ब्रह्म राक्षसवेतालाः कूष्पाण्डा नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्न दिर्भवेद्राग्नः तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपेत् सप्तशतीञ्चडीम् कृत्वा तु कवचम् पुरा यावत् धत्ते स शैलवनगाननम् तावत् तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी देहान्देव रमं स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः स्वस्ति श्रीवराः हरिहर ब्रह्म विरचितम् श्रीदेव्याः कवचं सम्पूर्णम् श्रीजगदम्बार्पणमस्तु